श्रीगणेशदत्तगुरुभ्यो नमः अथ चित्तस्थैर्यकरस्तोत्रम् अनसूयात्रिसम्भूत दत्तात्रेयमहामते सर्वदेवाधिदेवत्वम् मम चित्तं स्थिरीकुरु शरणागत दीनार्त तारकाखिलकारक सर्वचालकदेवत्वं मम चित्तं स्थिरीकुरु सर्वमङ्गलमाङ्गल्य सर्वाधिव्याधिभेषज सर्वसङ्कटहारिन्त्वं मम चित्तं स्थिरीकुरु स्मर्तृगामि स्वभक्तानां कामदूरिपुनाशनः भुक्तिमुक्तिप्रदत्वं मम चित्तं स्थिरीकुरु सर्वपापक्षयकरस् तापदैन्यनिवारणः योऽभीष्टदः प्रभुः सत्वं मम चित्तं स्थिरीकुरु य एतत्प्रयतश्लोक पञ्चकं प्रपठेत् सुधीः स्थिरचित्तः स भविष्यति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीमद्वासुदेवानन्दसरस्वतीस्वामीमहाराजविरचितं श्रीचित्तस्थैर्यकरस्तोत्रं श्रीगुरुदत्तात्रेयार्पणमस्तु